be 3 ohms. So 3 ohms in the beginning, 3 ohms in the ending, 2 to 1. So let's keep the sign straight. Oh, oh, oh. Good. You've done 1 to 20, right? Let's start. So we'll do the fourth pada, third pada like that. Let's do the tougher versions. Okay. Smaller versions, I'm very sure. First pada, second pada. First pada, third pada, you must be knowing. We'll do second pada and the fourth pada. That would be a one. Shitoshna. शीतोष्ण सुख दुःखदाः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यौ हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं Vanayos. वनयोस्तत्त्वदर्शिभिः Avinashi. अविनाशि तु तत्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ताः शरीरिणः अनाशिनो Panditaha. पण्डिताः सूचन्ति पण्डिताः न त्वेवाहं जातु नासं न Very good. त्वन्निर्जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारे Ayam hanti. नायौ हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् Rajyam surana. राज्यं सुराणमपि चाधिपत्यम् देहिनोऽस्मिन् यथा Sanjay Uvacha. सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तप न योचैति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोर् Yena sarvam. येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्युक्ताः Dhirastatra. धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः Samadukha. समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावः नाभावो Rishikeshaha. ऋषिकेशः गुडाकेश Tamuvacha. तमुवाच ऋषिकेशः रहस्यन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्त Rishikesham. ऋषिकेशं गुडाकेशः परन्तप Hmm. So when it is Rishikesham, it is Gudakesha. When it is Rishikeshaha, it is Prasanneva. Okay. Bhavishyamaha. न चैव न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारे यौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत् शिष्यस्तेऽहम् शिष्यस्तेहौषाधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमां वसपत्नमृद्धं राज्यं सुरा त्यक्त्वोत्तिष्ठ त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुम् तस्माद्युध्यस्व तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायौ हन्ति न हन्यते न जायते ब्रूहि तन्मे निश्चितम्
निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि Asking very purposefully tougher ones, they don't ask at all like this. Okay, it will be not so tough. Nanu shochanti panditaha. न शोचन्ति पंडिताः न त्वेवाहं जातु नासं न त्वन्नेमे जनाधिपाः Bhavo. नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः You're perfect. Well done. Well done. Only thing when you're practicing, practice to say slowly. Huh? This speed, don't say in front of the judge. Well done. Excellent. Have you had your lunch or not yet? I had. Oh. Good. I'll see you tomorrow again. Okay. Hari Om. Hari Om. Thank you. My pleasure. Hari Om. Hari Om. Design? I'm not sure. Not sure. Should I ask her? Because 35 to 40 is just No, because it's raw. It's still raw, so don't worry. You will get it. I'm trying ways to remember. Only practice. You'll have to chant it several times. So, okay. Let's do. You have sent her a text, right? Okay, I'm just sending her. I'm not sure of her number. I'll just send in the group. Join if possible. Okay. Let us start. स्वधर्ममपि चावेक्ष्य. स्वधर्ममपि चावेक्ष्य न चावेक्ष्यं न विकम्पितुमर्हसि. No चावेक्षम. Correct. चावेक्ष्य only. Apeksha only, sorry. Swadharmameti chavekshya navikampitumarhasi dharmyadhiyuddha shreyonyat kshatriyasya na vidyate yadrichaya chopapannam swargadvaramapavritam sukhinah kshatriyah partha labhante yuddhamidrusham. अथ चेत्त्वमिनं धर्मं संग्रामन्न करिष्यसि ततः स्वधर्मं कीर्तिं च Say that line तद्धित्वा again. Atha chetva. अथ चेत्त्वमिनं धर्मं संग्राम See. Atha chetvam dharmyam, not dharmam. धर्म्यम ओके अथ चेत्त्वमिमं धर्म्यम्. अथ चेत्त्वमिनं धर्म्यं इमम्. अथ चेत्त्वमिमन्. ओ मिनन् मिमन् मिमन् ओ हाँ. अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामन्न करिष्यसि तथ स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. अकी. अकीर्तिं चापि भूतानि कथयिष्यन्ति. कथयन्ति न ते कथयिष्यन्ति ते व्ययाम्. अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम्. सम्भावितस्य. सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मांस्यन्ते त्वां महारथाः. येषां च त्वं बहुमतः. येषां च त्वं बहुमतः त्वायास्यसि लाघवम्. Go slowly only. You by chanting slow, we get the time to recollect the next line. correct. भूत्वा यास्यसि लाघवम्. Avaj, go in this speed. भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यम् ततो दुःख. ततो दुःखतरन्नु किम्. Give me a minute. Hari Om Ridan.
Back from Hari Om. school. Have you had Yeah. your lunch? No, not yet. How much time you take for your lunch? I take like 30 minutes. I'll just say and go. You want to say and go. Okay. Ramesh, I will finish with him first and I'll take you back again. How many you have done, Ridan? Everything. 1 to 25? Yes. Okay. Let us start. Tough one or easy one? Tough one. Tough one. Let's do tough one. Shrutva PA. Oh, no, no. 25 you have done, right? Yeah. It's only till Okay. 25 for me. Okay, okay. Okay. तथा शरीराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शशाङ्को न पावकः न शोषयति मारुतः ओ न शोषयति मारुतः अच्छेद्योऽयम् अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः नायं हन्ति न अचलोऽयम् अचलोऽयं सनातनः अव्यक्तोऽयम् अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि य एनम् य एनं वेत्ति हन्तारं पुरुषं पुरुषर्षभ यश्चैनम् This uh, is the hungry stomach. Okay, this is not you. That lunch is not had, and it's 4 o'clock and still no lunch. It's so don't get worried. It will come. Ya enam veti hantaram. You want to drink some water? okay. Yes. From school, he will come online. In the backdrop, he will show. Not able to chant, he'll still hang on over there. Then he'll say he's traveling. He's so much committed. And he's not had lunch at 4 also. Singapore school timings are really weird, huh? My God. I was telling Arjun, you're crying for P6. You have so much schedule. Even secondary kids are joining and chanting from there, anywhere else, from the school. And also, you should come and see. I was telling him, he's like, my schedule is so squeezed. I'm so this thing. I don't have time for to play. I mean, so much, at this age. It's so funny to see. Yes. Relax, say it slowly. Yahinam veti. य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं ययेनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं Nasato. नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः Vinashi. अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत Dehinosmin. देहिनोऽस्मिन् यथा देहे कौमारयौवनञ्जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्याः तांस्ति तिक्षस्व भारत Yam यौ hina. हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं
सोमृतत्वाय कल्पते। तमुवाच तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। excellent, my dear. Your chanting is excellent. Your tone, pronunciations, very well done. And join Thank you. tomorrow again. Go and have your lunch, my dear child. Okay. Well done. Thank you, My, Varshaji. my Today pleasure. is the only day that I'm free. Other days I come home at like 8 o'clock. Oh, so tomorrow I don't get you. No, tomorrow is a HBL day for me, so I will come still. Okay, yeah, come. So I'll get. Yeah. And your competition is on Sunday, right? I'm not sure. I didn't check. Where do I check it? They must have sent you an email confirming. Oh, okay. I'll check it after I leave my. So if it is on Sunday, it will be much beneficial. On Saturday, I can give as much as time to anyone and everyone. I'm just keeping that day for you all on Saturday. Mhm. 19th. Sunday means this Sunday or next Sunday? Next Sunday. That is Okay. 20th. Mm. Okay. And also, I'm preparing for mid-year exams also. Yeah. But your voice, your chanting tone, everything is very pleasant. Krishna will hold your hand and take you through all your exams also and this competition also very well. He's seeing your sincerity, my dear. Mhm. Thank you, Varshaji. My pleasure. Go have your lunch. Hari Om. Hari Om. Hari Om. Okay, Hari Om, Alkaji. So what we are doing 31 to 40. You're not audible? Your mic is not connected? Alkaji's mic is not connected. You are not audible. Yes. Can you hear me now? Yes. Now it is Okay. connected. If I just put the headphones, because I'm at work, so I thought I put the headphones, but cannot hear. Okay. Okay. So now we are doing 31 to 40. All odd ones for Alkaji or even ones for Ramyaji. 31 onwards you can start. Swadharma. 31. Okay. Swadharmamapi cha. Swadharmamapi cha vekshya. Correct, right? Yes. Swadharmamapi cha vekshya navikampitum dharmyadhi yuddha shreyonyat. Dadha. Dharmyadhi. Dadha. Okay. Dharmyadhi yuddha shreyonyat kshatriyasya na vidyate. यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामन्न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् Okay. हत्वा प्राप्स्यसि हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः
सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ sorry तो युद्धाय तो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि नैवं पापम because pa अनुनासिका is ma. ओ नैवं okay नैवं पापमवाप्स्यसि 39th one. एषा ते एषा ते भिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि. very good. भिक्रमणाशोऽस्ति प्रत्य प्रत्यवायो न विद्यते स्वल्पम स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्. now we reverse it. All even for Ramya ji, all odds for sorry, all odds for Ramya ji or evens for Alka ji. Swadharma. तदपि चावेक्ष्य न विकम्पितुमर्हसि No, dharmya. धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते. यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम्. सुखिनः क्षत्रियाः पार्थ Correct. सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्. अथ चेत्त्वमिनं धर्मं अथ चेत्त्वमिमं धर्म्यं संग्रामन्न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि. So mine is 34. अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्यमां okay. अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्यमां कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्तिः मरणादतिरिच्यते. द्रणादु परतं मांस्यन्ते त्वं महारथाः येषां त्वं बहुमतः भूत्वा यास्यसि लाघवम्. अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः. Totally blank. You'll get it. अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम्. Is it karannu kim or tarannu kim? Tarannu kim. ततो दुःखतरन्नु किम्. हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्. तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः. सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ युद्धाय
Yeah. Correct. Tato yuddhaya yujyasva. Hmm. Tato yuddhaya yujyasva. Naivam papamavapsyasi. Hmm. एका ते भिहिता सांख्ये बुद्धिर्योगे त्विमौ शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि. Very good. Neha. नेहाभिक्रमनाशोऽस्ति. So, Dvitva. नेहाभिक्रमनाशोऽस्ति. No, Dvitva. Neha Bhikrama. Okay. नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्. Good. Good. So, in the second one, no, both of you have not done so very good. But the first one, you all are good. That means even ones, Alkaji is good. Sorry, odd ones, Alkaji is good. And odd ones are not so good for you, Ramyaji. Even ones are good for you. So the Okay. first round, both of you did very well. The second round, there was a struggle. So just have a look at it once and just chant once. Record in your own voice and keep so that you will be able to identify the mistake. But still tomorrow come with the next 5 verses. We'll do 31 to 45 tomorrow. So till but no, we'll actually have to do 25 to 45 because till 25 with kids it is happening. So 25 to 45 we will see tomorrow. Okay. Let's say 3 Om and end for today. Okay. Oh. Oh. Hari Om, everyone. Thank you. See you all Hari tomorrow. Om ji. See you Hari Om. tomorrow. See you. Hari Om.